वयम् अभ्यासः कुर्मः। प्रश्न 1। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। प्रश्न क। राधिका कथं चलति अस्मि? उत्तर कूर्दमाना। ख। गृहे कति अतिथ्यः सन्ति? उत्तर 5। ग। काम दृष्ट्वा शावकाः भीताः न भवन्ति? उत्तर राधिकाम्। भ। मार्जार्या कति शावकाः? उत्तर 4। अंग। राधिका मार्जार्याय किं ददाति? उत्तर क्षीरम्। च। चित्रवर्ण कः अस्ति? उत्तर सबलः। प्रश्न 2 है। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। प्रश्न क। मार्जारी शावकानां नामानि कानि? उत्तर मार्जारी शावकानां नामानि तन्वी, मृदु, सबल, भीम च सन्ति। प्रश्न ख। राधिका मार्जारी शावकान् किं पाठयति? उत्तर राधिका मार्जारी शावकान् अतिथि देवो भव इति पाठयति। प्रश्न ग। विशिष्टा अतिथयः के? उत्तर मार्जारी तस्या शावका च विशिष्टा अतिथयः। घ। पितामही राधिकां किं वदति? उत्तर पितामही राधिकां वदति राधिके अतिथयः कदा आगच्छन्ति इति न जानीमः, किन्तु यदा ते आगच्छन्ति तदा तेषाम् एतादृशी सेवा करणीया। अंग में है मार्जारी कदा राधिकाया पृष्ठतः आगच्छति? उत्तर यदा राधिका शावकानां समीपं गच्छति तदा मार्जारी राधिकाया पृष्ठतः आगच्छति। च। प्रश्न च है। मार्जार्या शावका कीदृशा सन्ति? उत्तर मार्जाराया शावका विशिष्टा अतिथयः सन्ति। प्रश्न 3 है। अधोलिखितानां वाक्यानां प्रश्नसूचक वाक्यानि लिखन्तु। तो लिखेंगे क। वृक्षः तत्र अस्ति? वृक्षः कुत्र अस्ति? ख। देवालयः अन्यत्र अस्ति? उत्तर देवालयः कुत्र अस्ति? ग। वायु सर्वत्र अस्ति? उत्तर वायु कुत्र अस्ति? घ। बालकाः एकत्र तिष्ठन्ति? उत्तर बालकाः कथं तिष्ठन्ति? माता अत्र अस्ति? उत्तर माता कुत्र अस्ति? प्रश्न 4। उत्पीठिकायां किम् अस्ति किम् नास्ति इति चित्रं दृष्ट्वा लिखन्तु। यहाँ लिखेंगे उत्तर में पुस्तकम, घटी, लेखनी, चषक, कूपी, स्यूत, संगणकम, वृक्ष, फलम, कंदुक। तो एक तो यहाँ लिखा हुआ है उत्पीठिकायाम घटी नास्ति, तो उसी तरह से यहाँ फिर लिखेंगे उत्पीठिकायाम लेखनी नास्ति, उत्पीठिकायाम चषक नास्ति, उत्पीठिकायाम कूपी अस्ति, उत्पीकाठायाम यस्तु अस्ति, उत्पीकाठायाम संगणकम अस्ति, उत्पीठिकायाम वृक्ष नास्ति। और 2 और है उत्पीठिकायाम वृक्ष नास्ति, उत्पीठिकायाम फलम नास्ति, उत्पीठिकायाम कंदुक अस्ति। प्रश्न 5 है। रेखाचित्रं दृष्ट्वा उदाहरणानुसारं वाक्यानि लिखन्तु। मार्जारः कुत्र अस्ति? मार्जारः अत्र अस्ति। सेवकः कुत्र अस्ति? सेवकः तत्र अस्ति। तो लिखेंगे छात्र कुत्र अस्ति?
छात्र अत्र अस्ति। मार्जारः कुत्र अस्ति? मार्जारः अत्र अस्ति। काकः कुत्र अस्ति? काकः अत्र अस्ति। दीपकः कुत्र अस्ति? दीपकः अत्र अस्ति। घटः कुत्र अस्ति? घटः अत्र अस्ति। सुधाखण्डः कुत्र अस्ति? सुधाखण्डः अत्र अस्ति। शिक्षकः कुत्र अस्ति? शिक्षकः अत्र अस्ति। बालिका कुत्र अस्ति? बालिका अत्र अस्ति। लेखनी कुत्र अस्ति? लेखनी अत्र अस्ति। माला कुत्र अस्ति? माला कुत्र अस्ति? माला अत्र अस्ति। अब उसके बाद फिर उसी तरह से इसको लिखेंगे। सेवकः कुत्र अस्ति? सेवकः तत्र अस्ति। विद्यालयः कुत्र अस्ति? विद्यालयः तत्र अस्ति। गायकः कुत्र अस्ति? गायकः तत्र अस्ति। घटी कुत्र अस्ति? घटी तत्र अस्ति। फलं कुत्र अस्ति? फलं अत्र अस्ति। गृहं कुत्र अस्ति? गृहं तत्र अस्ति। वाटिका कुत्र अस्ति? वाटिका तत्र अस्ति। हरिणः कुत्र अस्ति? हरिणः तत्र अस्ति। अजः कुत्र अस्ति? अजः तत्र अस्ति। मुष्कः कुत्र अस्ति? मुष्कः तत्र अस्ति। अब इसी तरह से फिर लिखेंगे। प्रकाशः कुत्र अस्ति? प्रकाशः सर्वत्र अस्ति। परमेश्वरः कुत्र अस्ति? परमेश्वरः सर्वत्र अस्ति। ज्ञानं कुत्र अस्ति? ज्ञानं सर्वत्र अस्ति। आकाशः कुत्र अस्ति? आकाशः सर्वत्र अस्ति। अन्वः कुत्र अस्ति? अन्वः सर्वत्र अस्ति। प्रकृति कुत्र अस्ति? प्रकृति सर्वत्र अस्ति। पुष्पाणि कुत्र अस्ति? पुष्पाणि सर्वत्र अस्ति। वायु कुत्र अस्ति? वायु सर्वत्र अस्ति। प्रेम कुत्र अस्ति? प्रेम सर्वत्र अस्ति। अब है एकत्र। बालकः कुत्र अस्ति? बालकः एकत्र अस्ति। मयूरः कुत्र अस्ति? मयूरः एकत्र अस्ति। मित्रं कुत्र अस्ति? मित्रम् एकत्र अस्ति। पुत्रः कुत्र अस्ति? पुत्रः एकत्र अस्ति। महिला कुत्र अस्ति? महिला एकत्र अस्ति। सेविका कुत्र अस्ति? सेविका एकत्र अस्ति। चटका कुत्र अस्ति? चटका एकत्र अस्ति। दोला कुत्र अस्ति? दोला एकत्र अस्ति। प्रश्न 6। भोजनशालायां किम् अस्ति इति पंचभिः वाक्यं लिखन्तु। यथा भोजनशालायां पाचकः अस्ति। यहाँ है चकपदानि पाचकः पात्रम तंडुला शाकानि अग्नि जलम। तो लिखेंगे भोजनशालायां पात्रम अस्ति। भोजनशालायां तंडुला अस्ति। भोजनशालायां शाकानि अस्ति। भोजनशालायां अग्निः अस्ति। भोजनशालायां जलम अस्ति। प्रश्न है 7। अधोलिखितेभ्यः वाक्येभ्यः अव्ययपदानि चित्वा लिखन्तु। क अमितः गृहात् बहिः गच्छति। बहिः। ख एकः वानरः वृक्षस्य उपरि तिष्ठति। उपरि। ग सः फलानि अधः क्षिपति। अधः। घ तत्र एकः बिडालः अस्ति। तत्र। अंग बिडालः गृहस्य अन्तः प्रविशति। अन्तः। प्रश्न 8। उदाहरणानुसारं कः कुत्र अस्ति कुत्र नास्ति इति लिखन्तु। सः वने अस्ति। सिंह वने अस्ति। सिंह कार्यालये नास्ति। इसी तरह से छात्र आकाशे नास्ति। छात्रः विद्यालये अस्ति। अब लिखेंगे मत्स्य समुद्रे अस्ति। मत्स्य वृक्षे नास्ति। मधुरता लड्डुके अस्ति। मधुरता कषाये नास्ति। उष्णता सूर्ये अस्ति। उष्णता चंद्रे नास्ति। वानरः नद्यां नास्ति। वानरः वृक्षे अस्ति। नौका जले अस्ति। नौका पर्वते नास्ति। अज्ञानं पंडिते नास्ति। अज्ञानं मूर्खे अस्ति। चंद्रः अमावास्यायां नास्ति।
चंद्र पूर्णिमायाम् अस्ति। अवकाश सोमवासरे अस्ति। अवकाश सोमवासरे अवकाश रविवासरे अस्ति। जिसमें जो है उसमें अस्ति और नास्ति लिखना है। धन्यवाद।